आरम्भं करोतु महोदय। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नमो गुरुभ्यो नमः। धन्यवादः महोदय। धन्यवादः। अस्तु, मया सर्वेषां परीक्षायाः उत्तरपत्रं दृष्टं। सर्वे सम्यक् कृतवन्तः। कक्षायां तु सर्वे वदन्ति ओ समासः कठिनः इति, परन्तु परीक्षायां सर्वे उत्तमरीत्या लिखितवन्तः। इतोपि अभ्यासम् आवश्यकं, परन्तु उत्तममस्ति। मम इसमें न सत्यम न सत्यम एवं एवं न महोदय। For whatever we are able to study, it's good. सर्वेभ्यः अनुभवः कथम् अस्ति परीक्षायाः? सुलभम् अस्ति वा, आसीत् वा, कठिनम् आसीत् वा? सुलभम् आसीत्, किञ्चित् अभ्यासं करणीयम्। अन्ये कोऽपि वक्तुम् इच्छति वा? अति सुलभम् अपि नास्ति, अति काठिन्यम् अपि नास्ति। अस्तु अस्तु अस्तु, वयं गतकक्षायां द्वितीया तत्पुरुषः तृतीया तत्पुरुषः इति दृष्टवन्तः। अद्य अग्रे सरामः। तस्मात् पूर्वं वदतु। स्लैड् सप्तदशकक्षायाः स्लैड् मध्ये Saptadasha, it's in the past. Let's talk at the end of the class, please. Okay. अस्तु, तत्पुरुषसमासः, तत्र कस्य पदार्थस्य प्राधान्यमस्ति? उत्तरपदस्य। प्रथमा तत्पुरुषस्य नियमः के? पूर्व, अपर, अधर, अर्ध, अस्ति, एत्। पूर्व, अपर, अधर, उत्तर, अर्ध। तेषां योजनं केन सह भवति? तेषां योजनं सुबन्तेन सह भवति। अवयविवाचक सुबन्तेन सह भवति। पूर्वपदं पदस्य विभक्तिः का? उत्तरपदस्य षष्ठी विभक्ति भवति। पूर्वपदस्य प्रथमा विभक्ति। एकम् उदाहरणं ददातु।
अर्धफलम् अर्धफलस्य अर्धं फलस्य उत्तमं रुक्मिणी महोदय एकदेशः इत्युक्ते कः एकदेशः इत्युक्ते भागं प्रथमा तत्पुरुषे तस्य अन्वयः कथं भवति कालस्य भागः लैक दिनाय दिनेषु लैक अर्धभागः पूर्वं दिनस्य किं भवति उत्तरभागः और पूर्वभागः पूर्वदिनं तस्य विग्रहवाक्यं किं भवति पूर्वं दिनस्य एवमेव सुलभमेव रोहिणी महोदय द्वितीया तत्पुरुषस्य नियमाः के नमस्ते महोदय नमस्ते द्वितीय तत्पुरुषे प्रथम पूर्वपदं द्वितीया विभक्ति अस्ति उत्तरपदं किमपि सुबन्तं प्रथमा विभक्तं किमपि वा प्रथमा विभक्ति एव प्रथमा विभक्ति एव परन्तु कानि पदानि भवितुम् अर्हन्ति उत्तरपदे श्रुत there's a series which I forgot स्मरति महोदय कोऽपि स्मरति वा श्रुति अति अतीत श्रुत अतीत पतित अप्यस्त प्राप्त आपन्न उत्तमं श्रित गत प्रत्यार्थपदानि श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न उत्तमम् एकम् उदाहरणं ददातु महोदय कृष्णश्रुतः पुनः वदतु कृष्णश्रुतः कृष्णश्रितः तस्य विग्रहवाक्यं किम् कृष्णं श्रुतः कृष्णं श्रितः कृष्णश्रितः कूपं पतितः कूपपतितः मार्गम् अत्यस्तः मार्गत्यस्तः इत्यादि उत्तमं रामनारायण महोदय तृतीया तत्पुरुषस्य कानिचन नियमाः सन्ति केचन नियमाः सन्ति किमपि एकं नियमं वदतु तृतीया तत्पुरुषस्य हेतुवाचकशब्दाः यथा आगच्छन्ति ते शब्दाः अन्यसुबन्तेन तृतीया तत्पुरुषे समस्यते हेतुवाचकशब्दाः तेषां का विभक्तिः तृतीया द्वितीया आरभ्य वदतु विद्यामान्यः विद्यया मान्यः विद्यामान्यः इति उदाहरणम् उत्तमं द्वितीया तत्पुरुषम् आरभ्य सप्तमी तत्पुरुषपर्यन्तं पूर्वपदं द्वितीया विभक्ति तृतीया विभक्ति एवं भवति सप्तमी विभक्तिः उत्तरपदं तु प्रथमा विभक्तौ भवति उत्तमं चैत्र महोदय अन्यः नियमः कः
अम्, अन्यः पूर्वपदं कर्ता अथवा करणं भवति। उत्तरपदे त प्रत्ययान्त पदम् अस्ति चेत् तदापि तृतीया तत्पुरुषः भवति महोदय। उत्तमम्। एकम् उदाहरणं ददातु। राम हतः, रामेण हतः। उत्तमं। रामहतः अत्र रामेण। अत्र राम कर्ता अस्ति, तृतीया विभक्त्याम् अस्ति, अतः रामेण। हतः हत अत्र त प्रत्ययान्त सुबन्त। उत्तमम् उत्तमम्। वयम् इतः पूर्वं हत रावणः इत्यपि दृष्टवन्तः। तत्र अपि त प्रत्ययान्तं पदम् आगच्छति। तस्य तृतीया तत्पुरुषस्य भेदः कः? तु बहुव्रीहिः अस्ति किल? सारी सत्यं, क्षम्यताम्। न वदतु महोदय, नो प्राब्लम्। म्यूट् मध्ये अस्ति इति। हत रावणः, तत्र पूर्वपदं त प्रत्ययान्त अस्ति महोदय। हतः रावणः येन सह। सो हत रावणः रामः इति। रामः। आम्। अत्र रामेण हतः, रामहतः रावणः इति वक्तुं शक्यते। रावणः भिन्नत्वम् अस्ति तत्र। किञ्चित् चिन्तितव्यम् अस्माभिः। झटिति किमपि निर्णयं न कर्तव्यम्। शारदा महोदय, तृतीयः नियमः कः? भवती म्यूट् मध्ये अस्ति। अस्तु, प्रायः सा नास्ति तत्र। मधुमती महोदय, भवती प्रयत्नं करोतु। मधुमती महोदय अपि नास्ति वा? हर्षा महोदय, भवती प्रयत्नं करोतु। ओके, पूर्वपदं तृतीयान्त विभक्त्याम् अस्ति। पूर्व सम कलह निपुणः मिश्रः इत्यादि शब्द उत्तरपदं प्रथमा विभक्ति समस्यते। उत्तमम्। उदाहरणं किम्? मासेन पूर्वः। सो मासः पूर्वः। तस्य अर्थः कः? पूर्वमासः वा मासस्य पूर्वभागं वा? मासेन पूर्वं। सो इट् डिपेण्डिङ्ग् आश्रित्यं द अदर् शब्दाः। इट्स् मासस्य पूर्वभाग और मासेन पूर्व। कथं मासेन पूर्वः? मासेन पूर्वः मासस्य पूर्वः द्वयोः भेदः अस्ति वा न वा? आम् अस्ति। सो मासेन पूर्व मीन्स् बिफोर् अ मन्त्। इदानीं फेब्रवरी मासः अस्ति। मासेन पूर्वः इत्युक्ते जनवरी मासः। मासस्य पूर्वः इत्युक्ते तत्र सेम् मास्, किन्तु तस्य पूर्वभागं। तस्य समासः कः? मासस्य पूर्वः, मासपूर्वः, तत्र समासः कः? इट्स् प्रथमा। उत्तमम्।
किञ्चित् चिन्तव्यम्। चिन्तितव्यं सत्यं तृतीयाविभक्त्यन्तं पदं पूर्वसदृशार्थक सम ऊनार्थकः कलह निपुण मिश्रशब्दैः समस्यते गुडेन मिश्रः गुडमिश्रः एकेन ऊना एकोन इत्यादि। रुक्मिणी महोदय चतुर्थः नियमः कः? न स्मरामि महोदय। कोऽपि स्मरति वा? भोजनं भोजनविषये महोदय मधुमती वदतु वदतु। तृतीयान्तं व्यञ्जनं व्यञ्जनपदं उत्तरपदं खाद्यपदार्थम् उत्तमम् उदाहरणं खाद्यपदार्थं दध्ना ओदनः। I said the same thing last week. दध्योदनः। किमपि अन्यम् उदाहरणं ओदनः दध्योदनः। अन्यम् उदाहरणं शाकैः व्यञ्जनं। शाकैः अन्नं। किमपि उत्तमं शाकैः अन्नं शाकैः ओदनः किमपि उत्तमं। प्रथमा आरभ्य तृतीया पर्यन्तं प्रश्नाः सन्देहाः सन्ति वा? मया एकमेव प्रश्नः महोदय। पुनः एकवारं एकदेशीवाचकशब्दः तु कालस्य भागः वा कालस्य भागं वा तद्? एकदेशः इत्युक्ते भागं विभागं भेदम् एवं प्रथम तत्पुरुषे यदि अवयवीवाचकपदं समयम् अथवा कालं सूचयति तत्र किमपि एकदेशवाचकशब्दः पूर्वपदं भवितुम् अर्हति। यदि अन्यपदम् अस्ति चेत् कालवाचकशब्दं विहाय किमपि अन्यं शब्दम् अस्ति चेत् तदा एव केवलं पूर्व अपर अधर उत्तर अर्ध अपरं गृहस्य अत्र उत्तरपदं गृहमस्ति अतः केवलं एते पञ्च पदानि एव भवितुम् अर्हति पूर्वपदे। परन्तु यदि उत्तरपदं कालं सूचयति अह्नः अह्नः दिनः दिनं रात्रिः तदा पूर्वपदं किमपि एकदेशसूचकपदं भवितुम् अर्हति। सायम् अपरं पश्चिमम् एवं। So we can't say sayam kayasya or something like that. अन्ये प्रश्नाः सन्देहाः सन्ति वा? अनन्तरं तत्रापि प्रथमा तत्पुरुषे अपि पूर्वपदस्य प्रथमा विभक्तौ एव अस्ति किल? न पूर्वपदं सर्वदा षष्ठी विभक्त्याम् अस्ति। क्षम्यतां न उत्तरपदम् आमाम् पूर्वपदं प्रथमविभक्त्यां भवति उत्तरपदं षष्ठीविभक्त्यां भवति सत्यम्। अनन्तरं द्वितीया अपि तादृशमेव पूर्वं तु द्वितीया विभक्तौ एव पूर्वशब्दः पूर्वपदं तु भवति। तृतीयाविभक्त्यामपि एवमेव तृतीया विभक्ति प्लस् प्रथमविभक्ति षष्ठ्याम् अपि एवमेव चतुर्थाम्। अस्तु वयमद्य षष्ठी सप्तमी तत्पुरुषसमासस्य किञ्चित् ज्ञानं प्राप्नुमः। किमित्युक्ते चतुर्थी पञ्चमी तत्पुरुषसमासानां समासयोः
बहवः नियमाः सन्ति। षष्ठी तत्पुरुषस्य एकः एव नियमः, सप्तम्याः अपि एकः एव नियमः। मिलित्वा अद्य पठामः। अग्रिमसप्ताहे चतुर्थी, तदनन्तरं पञ्चमी पठिष्यामः। षष्ठी तत्पुरुषसमासः अत्यन्तं सुलभमस्ति। रोहिणी महोदय, भवती कृपया पठतु। महोदय। षष्ठी तत्पुरुषसमासः षष्टिविभक्त्यन्तं सुबन्तेन समस्यते। तावदेव अवगतं वा? आं महोदय। वदतु, स्वीयभाषया वदतु। पूर्वपदं षष्टिविभक्ते अस्ति, हा, उत्तरपदं सुबन्तम्। एवमेव, किमपि अन्यः नियमः नास्ति। पूर्वपदं विभक्त्यन्तं सुबन्तम्, उत्तरपदं प्रथमाविभक्त्यन्तं सुबन्तम्। उदाहरणानि पश्यामः, पठतु। षष्ट्यन्तं सुबन्तं पूर्वपदं अधिकं सुबन्तम्, उत्तरपदं प्रथमाविभक्त्यां। देवस्य पूजकः, देवपूजकः। अवगतं किल? अग्रे महोदय, देवेन पूजकः अपि वक्तुं शक्नुमः वा? देवेन पूजकः अर्थः भिन्नः किल? Somebody who's being done puja by the deva. देवस्य पूजकः। रामस्य भक्तः हनुमान् अस्ति, रामस्य भक्तः। रामेण न हनुमता पूजितः, हनुमतः पूजितः, भिन्नत्वम् अस्ति किल? In one case, Hanuman is being, for Hanuman puja is being done. In another case, Hanuman is doing the puja. Atra That will become bahuvrihi. Will that become bahuvrihi then? प्रायः अत्र कः कोऽपि देवः अस्ति, तस्य पूजकः। चिन्तयतु, रामः देवः, तस्य पूजकः हनुमान् अस्ति। तो हनुमान् रामपूजकः, देवपूजकः अस्ति एवम्। अवगतं वा? आं महोदय। द्वितीयं देवस्य सेवा, देशस्य सेवा, देशस्य सेवा, देशसेवा। एतत् प्रयत्नं करोतु। राज्ञः पुरुषः, राजपुरुषः। कथं राजपुरुषः? राजन् नकारान्तं लोपः। प्रातिपदिके यदि नकारान्तः अस्ति, अत्र राजन् अस्ति, तस्य समासे समस्तपदे नकारस्य लोपः भवति। धन्यवादः महोदय। मधुमती महोदय, प्रयत्नं करोतु कृपया। सीतायाः पतिः सीतापतिः। उत्तमम्। एतदपि प्रयत्नं करोतु। भुवः भर्ता इत्युक्ते? भर्ता इत्युक्ते किम्? भर्ता इस् हस्बैंड। आर्य पतिः। भुवः भर्ता। भुवः कस्य पदस्य षष्ठी विभक्ति रूपमस्ति? प्रातिपदिकं किं तत्र? भुवि। भुवि वा?
आम्, भुवि अस्ति चेत् मतिवत् भवति। मति शब्दस्य षष्ठी एकवचनरूपं किम्? कोऽपि वदतु मतिशब्दस्य षष्ठी विभक्ति मतेः मतेः। मतेः So if it is bhuvi, then it would have been bhuvehe bharta. परन्तु अत्र भुवः अस्ति। कोऽपि जानाति वा? भू भू शब्दः समम्। भू अतः भूभर्ता। भूभर्ता इत्युक्ते कः? नारायण महाविष्णुः नारायण नारायणः महाविष्णुः। राजा राज्ञः विषये अपि वक्तुं शक्नुमः। So a raja is considered as bharta of the bhumi or the bhu. So साधारणतया नारायणः विष्णुः, परन्तु राज्ञः विषये अपि उपयोक्तुं शक्नुमः। भूपालः अभवत्। भूपालः, भुवः पालः। सत्यं। महोदय प्रश्नः सदापि मम प्रश्नः वर्तते देशस्य सेवा इति प्रश्नः तत्र अस्ति। देशस्य सेवा इत्युक्ते देशसेवा इति तद् किं सेवा फार् द नेशन्। अतः किमर्थं तद् देशाय सेवा न आगच्छति वा? अतः देशाय हितम् इति वयं वदामः। तद् अधिकतया मम मनसि पुनः पुनः आगच्छति एव। अस्तु, अत्रापि चतुर्थी तत्पुरुषे पूर्वपदं किं भवेत् इति नियमः अस्ति। एवम् एवम् अस्तु एवम्। अग्रिमसप्ताहे पश्यामः निश्चयेन। अस्तु। Mahodaya, I'm sorry. वदतु। The line got disconnected. चिन्ता नास्ति महोदय। अस्तु। So Bhuvaha, I lost that sequence. Bhuvaha. भू इति प्रातिपदिकम् अस्ति, तस्य षष्ठी एकवचनरूपं भुवः अस्ति। भूमेः भर्ता विष्णुः, नो चेत् नारायणः, नो चेत् किमपि राजा। धन्यवादः। अभ्यासं कुर्मः। चैत्रा महोदय। देवानाम् आलयः देवालयः। यदि एकवचनरूपम् अस्ति चेत् पूर्वपदस्य देवालयः। द्विवचनमस्ति चेत् देवालयः। पूर्वपदं षष्ठीविभक्त्यां भवति। एकवचने वा द्विवचने वा बहुवचने वा भवितुम् अर्हति, परन्तु समस्तपदे पूर्वपदस्य वचनं किम् इति समस्तपदं दृष्ट्वा वक्तुं न शक्नुमः। केवलं यदि वयं देवालयः अस्ति इति वाक्यमस्ति चेत् एकस्य देवस्य देवालयः वा देवयोः आलयः वा देवानाम् आलयः वा इति झटिति वक्तुं न शक्नुमः। किमपि अन्यं सन्दर्भम् अपि आवश्यकम्। आम् महोदय। शारदा महोदय। राज्ञः पुत्री राज्ञः पुत्री राजन् राजन् पुत्री। तत्र किं भवति? किं नकारान्तलोपः। उत्तमं। समस्तपदं किम्?
राजन् शब्दे नकारस्य लोपः भवति। किं तिष्ठति? If you take out the nakara, what will remain? राजा राजा। राजा पुत्री प्रातिपदिकमपि अस्ति। राजा प्लस पुत्री किं भवति? राजपुत्री राजपुत्री एव। रुक्मिणी महोदय। पाण्डोः पुत्रः पाण्डुपुत्रः। पाण्डुपुत्रः, उत्तमं। हर्ष महोदय। कथयोः कथनं कथयोः so it's a द्विवचन so it's कथा कथा कथनं कथा कथनं। कथायाः कथनं, कथयोः कथनं, कथानां कथनं, सर्वं कथा कथनमेव भवति। रामु महोदय। गुरोः दक्षिणा गुरुदक्षिणा। उत्तमं। गुरोः दक्षिणा गुरुदक्षिणा। मधुमती महोदय, इदानीं विग्रहवाक्यं वक्तव्यम्। दिलीपः अयोध्यायाः प्रजापतिः। प्रजानां पतिः प्रजापतिः। उत्तमं। प्रजानां पतिः प्रजापतिः। तत्र प्रजा शब्दस्य पदस्य लिङ्गं किं? प्रजा स्त्रीलिङ्गं। स्त्रीलिङ्गं। रामनारायण महोदय। योगी कर्मफलत्यागी भवति। योगी कर्मफलस्य त्यागी भवति। उत्तमं। चैत्र महोदय। सिंहः मृगराजः। मृगराजः मृगाणां राजः। मृगाणां राजा। मृगाणां राजः। अत्र राजा। राजा। अत्र किमपि किञ्चित् भिन्नत्वम् अस्ति। किमस्ति अत्र? राजः। अत्र राजन् नकारान्त पदं महोदय। अत्र मृगाणां राजा। अत्र राजा प्रथमविभक्त्याम् अस्ति राजा। अत्र राजन् इति प्रातिपदिकमस्ति। समस्तपदस्य प्रातिपदिकं किम्? मृगराज। मृगराज। पूर्वं नकारान्तपदमस्ति, समासानन्तरम् अकारान्तपुल्लिङ्गपदं भवति। एवमेव महाराजः, महाराजन् इति न, महाराज इति। अतः तस्य प्रथम एकवचनरूपं महाराजः इति भवति। महोदय, the karma phalatyagi, so karmasya phala, that is the way कर्मस्य फलं कर्मफलं सत्यं, तदपि लिखितव्यम्। षष्ठी अहं कक्षानन्तरं लेखिष्यामि। उत्तमम् उत्तमं। महोदय, कर्मणः फलं किल? क्षम्यतां, कर्मणः फलं। सत्यं सत्यं। इदानीमेव लेखिष्यामः। तदपि षष्ठी तत्पुरुषः एव। उत्तमं, धन्यवादः महोदय। तदनन्तरं क्षम्यतां, शारदा महोदय।
धर्मक्षेत्रे कुरुक्षेत्रे युधिष्ठिरः किमकुर्वत सञ्जय धर्मक्षेत्रे धर्मस्य क्षेत्रे धर्मस्य क्षेत्रे क्षेत्रे वा क्षेत्रः क्षेत्रं तदनन्तरं how do we get kshetre from kshetram धर्मस्य क्षेत्रं कुरुक्षेत्रे न धर्मस्य क्षेत्रं धर्मक्षेत्रं परन्तु अत्र धर्मक्षेत्रे अस्ति so what else do we need to do तस्मिन् तस्मिन् उत्तमं धर्मस्य क्षेत्रं तस्मिन् अनन्तरं कुरुक्षेत्रे कुरोः क्षेत्रं अनन्तरं कुरोः क्षेत्रं तस्मिन् तस्मिन् कुरोः वा कुरूणां वा किमपि कुरोः कुरूणामपि सत्यमेव प्रायः कुरूणाम् उचितं भवेत् उत्तमम् हर्ष महोदय दुर्योधनः पाण्डवानीकं व्यूढं दृष्टवान् पाण्डवानीकं सो पाण्डवानाम् अनीकम् अनीकम् इत्युक्ते सैन्य अत्र किमपि अन्यं कर्तव्यं वा तं योजनीयम् अनीकः रुक्मिणी महोदय अनीकः और अनीकम् अनीकः दृष्ट्वा वदतु एतत् करोतु सः आचार्यम् उक्तवान् पाण्डुपुत्राणां महती चमूं पश्य इति पाण्डोः पुत्राः तेषाम् उत्तमम् महती चमूं महान् चमूः चमू इति स्त्रीलिङ्गं स्त्रीलिङ्गं महती चमू चमू ईदृश समासः महती चमूः it's the mahat it's still under bahuvrihi. He said it's a mahat shabda, this thing I'm not sure. अत्र कर्मधारयः इति अस्ति कर्मधारय वदतु उपमानपूर्वपद कर्मधारय अत्र कर्मधारय समासः तत्पुरुषसमासस्य एकः प्रभेदः अस्ति किं भवति इत्युक्ते कर्मधारयस्य बहुव्रीहेः भेदः सुलभमेव कर्मधारय डायरेक्टली टॉक्स अबाउट that padam only where the उत्तरपद प्राधान्यं भवति अत्र चमोः विषये अस्ति बहुव्रीहि तु अन्यपदस्य विषये अस्ति
So they are very similar. भवान् पाठयति स्म when you were doing बहुव्रीहि समासः. कर्मधारयस्य विषये न पाठयितवान्. No, I पठिष्यामि. We'll look at Karmadharaya another time, but since it came up, I am just giving a very brief introduction. So I न अवगतं मया न अवगतं. So कर्मधारय इत्युक्ते चिन्ता मा करोतु. We'll study it in detail. Okay. रोहिणी महोदय प्रयत्नं करोतु. पशुपति पंचनाय नमो. पशुपति महाधनुर्भंजनाय नमः. नमो. पशुपति कः? पशुपतिः पशुपति पशूनां पतिः. सत्यं, परन्तु कस्य विषये धनुः अस्ति? पशुपतिः इत्युक्ते कः? पशुपति पशुपति शिव. शिव. भंजन इत्युक्ते भंजन अर्थं न जानामि. कोऽपि जानाति वा? भंजन इत्युक्ते भग्नं करोति. भग्नं, ब्रेकिंग. पशुपतिः इति कोऽपि अस्ति, तस्य धनुः अस्ति, तस्य धनोः कोऽपि भञ्जनं कृतवान्. कः करोति? कः? रामः. इदानीं प्रयत्नं महोदय. धनुर्भञ्जनाय समासं न. let Rohini Mahodaya try and then we'll have a discussion. Mahadhanuhu is this Mahadhanu. धनुः तस्य लिंगं किम्? धनुः स्त्रीलिंगं. पुल्लिंगं. So Maha will it be Maha? महत् शब्दस्य पुल्लिङ्गरूपं किं? प्रथम एकवचनं महान्. महान् धनुः, महाधनुः. तदनन्तरं धनुर्भञ्जनाय. कस्य धनुः अस्ति? महान्. पशुपति महान्. So you have done this. Mahan dhanuhu, mahadhanuhu. Mahan dhanu. Which is good. Then go for whose dhanu is it? Whose mahadhanu is it? Pasupatinam mahadhanu. Pashupatinam va? Katham? Pashupatehe mahadhanuhu. पशुपति महाधनुः. तस्य किं भवति? भञ्जनं. पशुपति महाधनुः धनुः भञ्जनाय. भञ्जनः. चतुर्थी विभक्ति. तस्मै. उत्तमम्.
प्रथमं महान् धनुः महाधनुः इति कर्मधारयः. So forget about this. We'll study it in a future class. Mahadhanuhu. Then whose Mahadhanuhu is it? Pashupatehe Mahadhanuhu. Pashupati Mahadhanuhu. So this is the description or the talking about the Dhanu. Then Mahadhanoho Bhanjanaha. Pashupati Mahadhanoho Bhanjanaha. Pashupati Mahadhanur Bhanjanaha iti asti. So this is Rama. So अत्र किम् अस्ति भञ्जनाय. So तस्मै यथा भवत्या तस्मै. अत्र पशूनां पतिः पशुपतिः इत्यपि लेखितव्यम्. अहम् अनन्तरं लेखिष्यामि. एतत् अवगतं वा सर्वेभ्यः? महोदय, मम भिन्नप्रश्नः वर्तते. नमो नमो इति पदस्य अन्ते विग्रहस्य लोपः कथं भवति? नमः एव भवितव्यं किल? क्षम्यताम्, एतत् समासस्य विषयः नास्ति. I just took a fragment from a गीतं. अस्तु, अहं नमः इति लेखिष्यामि. तदनन्तरं भिन्नप्रश्नाः सन्ति इति उक्तवान् भवान्. तदनन्तरं किम्? न तदेव, समासं विहाय अन्यप्रश्नः तदेव. अस्तु, नमः इति अहं परिवर्तनं करोमि. सर्वेभ्यः एवं करणम् अवगतं वा? महोदय, प्रश्नः अस्ति. पृच्छतु. धनुर्भञ्जनाय धनोः भञ्जनः धनुषः भञ्जनं धनोः. इस् इट् धनोः और धनुषः भञ्जनं? धनुष शब्दः किल? सत्यं महोदय, धनुषः एव. धनुषः वा? अस्तु. धनुः अपि अस्ति. धनुः अपि अस्ति, धनुः अपि अस्ति. धनुः. ओके, अस्तु. ओके, धनुः अपि अस्ति. धनुष. धनुष. ओके. धनुषः. तत्र धनुः. बट धनुः अपि अस्ति. सो धनुष अपि अस्ति. पुल्लिङ्ग धनुः बो इति. धनुष् इति नपुंसकलिङ्गं पदमस्ति. तदपि अस्ति. सो धनुषः नो चेत् धनोः. परन्तु धनुर् वाट् वास् द थिङ्ग्? धनुर्भञ्जनः रेपः कथम् अस्ति? धनुः. बट धनु इस् द प्रातिपदिकं किल? परन्तु अत्र धनोः भञ्जनः धनुर्भञ्जनः. No, but see, usually you just take the प्रातिपदिकं, right? प्रातिपदिकमेव वयं स्वीकृतम् अत्र. But समस्तपदे प्रातिपदिकं. रेपः समस्तपदे प्रातिपदिकमेव. ओके, अस्तु. बट द रेपः, where did we get that रेपः from? अत्र किं भवति? धनोः भञ्जन. See, it looks like a samasa. I mean, sandhi, not samasa. Not samasa. सत्यं. सत्यं.
So पशुपति महाधनुः, परन्तु एतत् सर्वम् एकमेव पदमस्ति किल? No, Pashupati Mahadhanur, Dhanuhu, or it should be Dhanum Bhanjanaya. धनोः भञ्जनः. Dhanoho, okay, no, Dhanoho Bhanjanaya. But if you want to make it a samasam, Repaha shouldn't be there because the Pratipadikam is Dhanu, right? Pashupati Maha Dhanu, because we remove the Visarga. So the Repa shouldn't be there. If the Repa is there, then it becomes a Sandhi. सत्यं चिन्तनीयम् एतत्तु किमपि गीते अस्ति अस्तु किञ्चित् चिन्तनीयं चिन्तयित्वा अहं वक्ष्यामि तदनन्तरम् अस्तु धन्यवादः धन्यवादः अस्तु महोदय मम प्रश्नः तस्मिन् विषये एव शङ्कराचार्यस्य गुरुवष्टकम् इति अस्ति किल तत्र गुरोरुक्तवाक्ये मनो यस्य लग्नम् इति पदमस्ति अतः गुरु तत्र गुरुणा उक्तवाक्ये इति गुरुणा उक्तः इति तत्र गुरोरुक्त इति एव अस्ति गुरुक्त इति नास्ति कथं तत्र तस्मिन् विषये एव मया स्मरणम् अभवत् तत्र विसर्गः तत्रापि आगच्छति इति even it also has gurorangri padme it is not gurorangri तत्र गुरोः अङ्घ्रिरेणुः इति तत्र समासः न किल तो गुरोः पादं तस्य अर्थं गुरुपादं केवलं सन्धिकार्यम् अस्ति रामनारायण महोदय पुनः गुरुणा किम् अस्ति तत् गुरोरुक्तवाक्ये मनो यस्य लग्नम् इति तदेव पश्यन् अस्मि So there is nothing, I mean that is Guroho Uktavakye, that's again Sandhi there. ओ एवं वा गुरोः उक्तवान् किं तस्य अर्थः कः गुरुः उक्तवान् भवेत् किल गुरोः उक्तवान् कथम् अस्तु अस्मिन् विषये गुरोः उक्तवान् इस् वचन Guror Uktavakye is Guroho Uktavakye again Sandhi eva, no? I don't he think. said Uktavan, I think. Uktavan? No, Uktava, Guror Ukta. Astu, Guroho Uktaha. Tatra Sandhi. Astu. Agre gacchamaha. वयं दृष्टवन्तः देवालयः इत्युक्ते देवस्य आलयः देवयोः आलयः देवानाम् आलयः एवमेव बाणेन हतः नो चेत् बाणाभ्यां हतः बाणैः हतः सर्वं बाणहतः एव अस्ति परन्तु यदि पूर्वपदे अस्मद् युष्मद् शब्दौ भवतः चेत् किंचित भिन्नत्वम् अस्ति
समासे यदि अस्मद् युष्मद् शब्दयोः किं भवति एकवचने अस्ति चेत् मत् त्वत् इति आदेशः भवति। उदाहरणं पश्यामः। मम गृहं, मम षष्ठी गृहं, मम गृहम्। अत्र मम तस्य प्रातिपदिकं किम्? अहम् अस्मद्। अस्मद् शब्दः अत्र अस्मद् गृहं न, एकवचने मत् इति भवति। मत् गृहं, मद् गृहं। परन्तु द्विवचने बहुवचनेन किमपि परिवर्तनं न भवति, अस्मदेव भवति। अस्मद् गृहम्। आवयोः गृहम् अस्मद् गृहम्, अस्माकं गृहम् अपि अस्मद् गृहमेव। एवमेव तव पुत्रः, तव इति युष्मद् शब्दस्य एकवचनरूपमस्ति। त्वत् पुत्रः, तव पदस्य त्वत् इति परिवर्तनं भवति। त्वत् पुत्रः। द्विवचने बहुवचने तु युष्मत् युष्मदेव तिष्ठति। सो युष्मत् पुत्रः। केवलं षष्ठी तत्पुरुषे एव न, अत्र पश्यन्तु, त्वया कृतं समासः कः समासः एतत्? तृतीया तत्पुरुषः। त्वया कृतम्, अत्रापि त्वया बिकम्स् त्वत्, त्वत् कृतं। द्विवचने बहुवचने युष्मत् युष्मदेव तिष्ठति। सो युष्मत् कृतम्। अत्र एकः प्रश्नः अस्ति। युष्मद् कृतं किमपि किमर्थं नास्ति? युष्मत् कृतं किम् अस्ति? जष्ट्वं वा? It's the opposite of just other sadi. Chatva. जष्ट्वे तु तकारस्य दकारः भवति, चर्त्वे दकारस्य तकारः भवति। सत्यम्। एषः नियमः सर्वेषु समासेषु भवति। झटिति एकम् अभ्यासं कुर्मः। तव दासः, हर्षमहोदय भवती करोतु। त्वद्दासः। त्वद्दासः। अत्र जष्ट्वम् आगच्छति। त्वत् दासः, त्वद्दासः। रुक्मिणी महोदय। रुक्मिणी महोदय। युष्मद्दासः। युष्मद्दासः। रामु महोदय। रामु महोदय अस्ति वा? अस्तु। रोहिणी महोदय। रोहिणी महोदय भवती मम दायित्वं अस्मत् दायित्वं मम एकवचने अस्ति। एकवचने अस्ति चेत् किं कर्तव्यम्? अत्र पश्यतु, अहं दर्शयामि। मम मत् becomes स्वत्। मत् दायित्वं मद्दायित्वं। आवयोः दायित्वम् अस्माकं दायित्वम् अस्ति चेत् अस्मत् दायित्वम्। अस्मत् दायित्वम्। उत्तमम्। मधुमती महोदय। अस्माकं कर्तव्यम् अस्मत् कर्तव्यम्। अस्मत् कर्तव्यम्। अत्रापि चर्त्वम् अस्ति। चैत्र महोदय।
भवता कृतं अ, भवता कृतं भवत् कृतं वा भवत् कृतं द्विवचने किं भवति? द्विवचने युष्मत् कृतं भवत् शब्दस्य प्रातिपदिकं किम्? भवद्भ्याम् अत्र प्रातिपदिकं किम्? भवद्भ्यां भवद्भ्यां भवत् तस्य भवत् महोदय भवत् इति प्रातिपदिकम्। आम् एषः नियमः केवलम् अस्मद् युष्मत् शब्दयोः एव। इदानीं वदतु। भवत् कृतं क्षम्यतां महोदय न अवगतम् न अवगतं वा? अस्तु, चिन्ता नास्ति। यदि पूर्वपदम् अस्मद् युष्मद् शब्दौ स्तः चेत् तस्य एकवचने एव मम इत्यस्य मत्, तव इत्यस्य त्वत्, त्वया इत्यस्य त्वत् एवं भवति एकवचने। द्विवचने वा बहुवचने वा प्रातिपदिकं सहितं समासं भवति as usual. सो अत्र एकवचने अस्मद् गृहं न मम गृहं, युष्मत् पुत्रः न त्वत् पुत्रः। अन्यत्र एषः नियमः न भवति। देवस्य आलयः, देवयोः आलयः, देवानाम् आलयः। देवालयः सो अत्र भवत् भवत् कृतं भवत् कृतं सर्वत्र भवत् कृतमेव। अत्र प्रातिपदिकम् अस्मद् नास्ति, युष्मत् नास्ति. So the normal rules apply. So just by looking at bhavat kritam, we don't know if it is bhavata kritam or bhavatbhyam kritam va bhavatbhihi kritam. Just like devalayah, devasya alayah va devayoho alayah va devanam alayah iti na vaktum shaknumah. Evam atrapi na vaktum shaknumah. So all of these is just bhavat kritam, just like any other regular samasa. So only if we have अस्मद् और युष्मद्, this particular rule applies for एकवचन. इदानीम् अस्तु महोदय। सर्वेभ्यः अवगतं वा? अस्तु, अग्रे सरामः। सप्तमी तत्पुरुषसमासः। रामनारायण महोदय कृपया पठतु। सप्तमी विभक्त्यन्तं प्रवीण पंडित कुशल निपुण पटु समर्थ शूरार्थ शब्दैः शौण्ड धूर्त कितव शब्दैः च समस्यते। अर्थः कः? यथा यथा प्रवीण इति अथवा पंडितः इति उत्तरपदं भवति, सप्तमी विभक्त्यन्तं पूर्वपदं भवति, अतः शास्त्रेषु पंडितः इति, शास्त्रपंडितः इति। शास्त्रपंडितः, शास्त्रेषु पंडितः, शास्त्रपंडितः। अत्रापि शास्त्रे पंडितः, शास्त्रयोः पंडितः, शास्त्रेषु पंडितः, सर्वत्र शास्त्रपंडितः एव समस्तपदम्। पूर्वपदं किमपि सप्तमी विभक्त्यन्तं पदमस्ति, उत्तरपदं तु प्रवीण पंडित कुशल निपुण पटु समर्थ शूरार्थ
So it's not just Pravina, Pravinartha, Panditartha, evam. Pravina, Pandita, Kushala, Nipuna, Patu, Samartha, etat sarvam paryaya padani, etat sarvani, etani sarvani. Ila? They all mean more or less the same thing. Shaunda, Dhurta, Kitava ityukte. कोऽपि जानाति वा? धूर्त कामन् पदम्. कलह अत्रापि शौण्ड धूर्त कितवा एतानि पदानि अपि सामर्थ्यं कौशल्यम् एव बोधयन्ति, परन्तु नेगेटिव् कनोटेशन् अस्ति अत्र. एते अपि कोऽपि क्रीडायां शौण्डः अस्ति चिन्तयतु, क्रीडशौण्डः, but that has a negative connotation. क्रीडायां प्रवीणः, क्रीडप्रवीणः, it's a positive connotation. क्रीडायां शौण्डः, it has a negative connotation. So maybe he plays for money and he loses money half the time, cannot take care of his family. Eva. So dhurta again skillful but in a bad way. Kitava, same meaning, paryaya padam, skillful in a bad way. Kitava is deceitful. Satyam. But he is skilled at deceiving others. Not everybody can deceive others, no? You have to have a skill in that. Kitavasya vachanam iti Oh, evam va. So Shakunihi in Chaturanga play. Kim punah vadatu mahoday? Shakuni, Duryodhanasya matulaha. Dyute shaundaha. द्यूते निपुणः एव, परन्तु सः दुर्मार्गस्य विषये उपयोगं करोति. अतः द्यूते शौण्डः शकुनिः. उत्तमम्. उदाहरणं पठतु रामनारायण महोदय. वीणायां प्रवीणा, वीणा प्रवीणा. एकं वाक्यं वदतु. शारदा वीणा प्रवीणा. उत्तमं. चैत्रा महोदय. वेदे पंडितः. वेदे पंडितः वेद पंडितः. नो वेद पंडितः. वेद पंडित. वेद स्त्रीलिंग पदं न वा? एवं वा? न महोदय, पुल्लिङ्गः वेदः. पुल्लिङ्गः वेदः इति. वेदस्. वेदः पुल्लिङ्गमेव. सो अत्र वेदपण्डितः. वेदे पण्डितः, वेदपण्डितः, वेदयोः पण्डितः, वेदपण्डितः, वेदेषु पण्डितः, वेदपण्डितः. So that we won't be able to say ekavachanam va, dvivachanam va, bahuvachanam va. वाक्यं रचयतु. वेदपण्डितः वेदपण्डितः ध्यायति. उत्तमं. शारदा महोदय. काव्ये कुशलः. काव्ये कुशलः. काव्येषु कुशलः.
No. Samasthapadam. So take the Pratipadikam of this, Pratipadikam of this. काव्यकुशलः Ah, काव्यकुशलः Kavya-kushalः. Vakyam rachayatu. आम्। कालिदासः काव्यकुशलः उत्तमम्. हर्ष महोदय. अक्षेषु शौण्डः द्यूतक्रीडायां निपुणः यथा शकुनि अक्षेषु अक्षशौण्डः अक्षशौण्डः. शौण्डः प्रवीणः. अक्ष इत्युक्ते if you watch the old movies showing Mahabharata story, they show the dice. They are not the regular dice we play with. It's very long. कोऽपि स्मरति वा? एवं भवति, क्यूब शेप मध्ये अस्ति. तस्य नाम अक्षः इति अस्ति. अक्षेषु शौण्डः. अक्षेषु इत्युक्ते क्रीडा. महोदय, वदतु. चाट् मध्ये मया प्रेषितम्. अत्र शिवभुजङ्गस्तोत्रे प्रथमश्लोकस्य विवरणं तु गणेशस्य भवति. तत्र शङ्कराचार्यैः लिखितमस्ति जगत्त्राणशौण्डम् इति. परन्तु तत्र प्रायः नेगेटिव् कनोटेशन् नास्ति किल? प्रेषयामि. साधारणतया महान्तः गणेशश्लोकरूपेण एतत् स्वीकुर्वन्ति, यथापि तत् शिवभुजङ्गे अस्ति. जगत्त्राणशौण्डम् अतः जगत् तारयति. शौण्डम् अत्र नेगेटिव् कनोटेशन् नास्ति. परन्तु अधिकतया तादृशं भवति इति भवान् वदति. सत्यम्. आदि शङ्कराचार्येण विरचितं वा? आम्. If he used it, then we have to take it in a positive. प्रश्न अपि रामनारायणन्, उत्तरमपि रामनारायणन् ददाति. अस्तु, इदानीं वदतु हर्ष महोदय, वाक्यं वदतु. अक्षशौण्डः शकुनिः. अस्तु, रुक्मिणी महोदय. न दृश्यते वा? न दृश्यते. ओ, क्षम्यताम्, अहं शेर् न करोमि वा? क्षम्यताम्. इदानीं दृश्यते वा? अस्तु महोदय. स्त्रीषु धूर्तः. स्त्री धूर्तः. वाक्यं. Now in a positive manner or a negative connotation? स्त्री धूर्तः. एकस्य नाम झटिति मनसि आगच्छति. दुःशासनः, रावणः. उत्तमम्. एवमेव अन्ये झटिति कुर्मः. रामु महोदय नास्ति, रोहिणी महोदय विग्रहवाक्यं वदतु, वाक्यमपि वदतु. रोहिणी महोदय. मधुमती महोदय. पाककुशला, पाके कुशला. वाक्यं. नळमहाराजा पाके कुशला
कुशला वा स्तः सः कुशलः स्तः हा, कुशलः स्तः हा। रोहिणी महोदय वदतु। रणशूरः रणे शूरः वाक्यम् अर्जुनः रणे शूरः रणशूरः। रामनारायण महोदय। क्रीडापटुः चतुराङ्गणे गुकेशः क्रीडापटुः विग्रहवाक्यं क्रीडायां पटुः क्रीडायां पटु। चैत्रा महोदय। संस्कृतपण्डितः संस्कृतपण्डितः संस्कृतं पाठयति। विग्रहवाक्यं संस्कृते पण्डितः। उत्तमं। शारदा महोदय। शास्त्रनिपुणः शास्त्रे निपुणः शास्त्रे निपुणः शास्त्रेषु निपुणः किमपि। वाक्यं शास्त्रेषु मम गुरु शास्त्रनिपुणः। जयकुमार महोदय शास्त्रनिपुणः अस्ति। उत्तमम्। अस्तु, एका स्तुतिः अस्ति सुवर्णमाला स्तुतिः इति नाम्ना। कोऽपि जानाति वा? प्रसिद्धं। शङ्कराचार्यैः कृतम्। एतदपि शङ्कराचार्येण कृतमस्ति। तत्र द्वितीयः श्लोकः अस्ति। पठतु महोदय। रामनारायण महोदय पठतु। आखण्डलमदखण्डन पण्डित तण्डुप्रियचण्डीश विभो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम्। पुनः एकवारं सर्वं पठतु। आखण्डलमदखण्डन पण्डित तण्डुप्रिय चण्डीश विभो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम्। तत्र समासकार्यं विग्रहवाक्यं कुर्मः। सुलभं पदं प्रथमं स्वीकुर्मः। चण्डीशः। चण्डीनां चण्ड्याः ईशः चण्डीशः। चण्ड्याः ईशः चण्डीशः। कः समासः? षष्ठी तत्पुरुषः। अनन्तरं तण्डुप्रियः तण्डुप्रियः तण्डोः प्रियः। तण्डोः प्रियः समासः षष्ठी। तण्डुप्रियः तत्रापि षष्ठी तत्पुरुष। चण्डिका। चण्डी इत्युक्ते अम्बा। अम्बा। तण्डु कः? तण्डुप्रियः कस्य विषये श्लोकः? शिवस्य विषये। सो अत्र शिवस्य विषये अस्ति। सः तण्डुप्रियः अस्ति इति। तण्डोः प्रियः इत्युक्ते गणेशस्य प्रियः वा? न, शिवस्य प्रियः एव। तण्डुः इति शिवस्य गणे एकः अस्ति। यथा नन्दी अस्ति एवमेव तण्डु इति अपि अन्यः कोऽपि अस्ति। कोऽपि जानाति वा तण्डुः इति कः इति? तण्डु तस्मादेव ताण्डव इति आगच्छति। अस्तु, चिन्तयित्वा इदानीं प्रथमं पदम्। आखण्डलमदखण्डन
आखण्डलमतखण्डने पण्डितः। आखण्डल खण्डलः कः? आखण्डलः न जानामि। आखण्डल आखण्डलः कः अस्ति इति? इन्द्रः। इन्द्रमदनखण्डनपण्डित इति चिन्तयतु। इन्द्रस्य आखण्डलस्य मदम् आखण्डलमदम् आखण्डलमदम् अनन्तरम् आखण्डलमदनस्य खण्डनः आखण्डमदखण्डनः अथवा मदखण्डनम् अनन्तरम् आखण्डलमदखण्डने पण्डितः शिवः। उत्तमं। तत्र समासः कः अन्तिमस्य? खण्डने सप्तमी तत्पुरुषः। सप्तमी तत्पुरुषः। उत्तमम्। आखण्डनस्य मदः आखण्डलमदः आखण्डलस्य अत्र लकारः स्थापयामि। आखण्डलमदस्य खण्डनः आखण्डलमदनखण्डनः पुनः षष्ठी तत्पुरुषः। तदनन्तरम् मदखण्डने पण्डितः मदखण्डनपण्डितः सप्तमी तत्पुरुषः। सर्वेभ्यः अवगतं वा एतत्? प्रश्नः अस्ति वा? वदतु रुक्मिणी महोदय। No doubts. सुलभमेव किल? सुलभमेव। द्रष्टुं तु कठिनं दृश्यते, कठिनं पदं दृश्यते, परन्तु अर्थं तु सुलभमेव। तण्डुप्रिय तण्डोः प्रिय चण्डीशः चण्ड्याः ईशः। पदस्य अर्थं ज्ञात्वा सुलभमेव। एतदेव भवती यदा पाकं करोति, इव्निङ्ग् वाक् गच्छति, एतदेव मनसि चिन्तयतु। कारयानं चालनसमये एतत् चिन्तयतु। चैत्र महोदय। सुवर्णमालास्तुतिः एव अन्यः श्लोकः। दयनीयश्च दयालुः को अस्ति मदन्यस्त्वा धन्य इह वद भो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम्। प्रथमपादस्य अर्थः कः? दयनीयश्च दयालु को अस्ति कः अस्ति? दयनीयः च दयालुः कः अस्ति? सो दयालुः वदतु। दयालु इत्युक्ते दयालु is a compassionate one. दयालुः कः अस्ति? दयालुः महोदय। धन्यवादः। सन्धिविच्छेदं करोतु अत्र। मद अन्य अत्र विषयद्वयमस्ति। कोऽपि दयनीयः अस्ति, कोऽपि दयालुः अस्ति। यूस् दट् एस् अ हिंट।
So obviously Dayaniyaha will be Shiva. दयालु अपि शिवः क्षम्यताम् दयालुः शिवः शिव दयनीयः कोऽपि एतत् गीतं गायति सः दयनीयः अस्ति विषयद्वयम् अत्र अस्ति मद अन्यः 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 त्वदन्य अपि अस्ति अन्यः तत्र सकारादेश अस्ति सन्धि अस्ति तत्र सन्धिविच्छेदं करोतु प्रथमम् अन्यः त्वत् नै नाट् त्वत् त्वतेव त्वत् अन्यः वा त्वत् अन्य किन्तु तत्र मद अपि अस्ति अस्ति वा मदन्य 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 मत् अन्य वा नै मत् अन्यः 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 त्वत् अन्यः इह वद भो सो भो मीन्स् संबोधना अस्ति अत्र वद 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 मध्यमपुरुष एकवचने अस्ति आमां वद भो भवान् वदतु इति इह अन्य इह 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 अस्ति इति वा अर्थः इहलोकम् इति वदामः किल इहलोकम् अस्मिन् प्रपञ्चः अस्मिन् प्रपञ्चे कोऽपि दयनीयः अस्ति कोऽपि दयालुः अस्ति अत्र कः किम् अस्ति इति अत्र अस्ति रेस्पेक्टिव्ली इति कः दयनीयः अस्ति कः दयालुः अस्ति अत्र अत्र अन्यः दयनीयः अन्यः न मत् अन्यः मत् दयनीयः अन्यः wait a second let the speaker speak मत् अन्यः दयनीयः कः अस्ति इदानीं एवं दयालु इत्यस्य विषये वदतु दयालु त्वत् अन्यः अन्यः दयालुः कः अस्ति इह वद भो अस्मिन् इह अस्मिन् लोके अस्मिन् प्रपञ्चे मत् अन्यः दयनीयः कः अस्ति त्वत् अन्यः दयालुः कः अस्ति अवगतम् The beautiful sloka. Just absolutely beautiful. So मत् अन्यः वयं दृष्टवन्तः मत् कदा आगच्छति अस्मत् शब्दो let I'm sorry please अत्र अस्मत् शब्दः मत् इति किं वचनम् एकवचनं so mat anyah it became madanyah because of what sandhi mat anyah is it chartva sandhi became the became this is jashtva sandhi jashtva sandhi एवम् अत्रापि अस्ति त्वदन्यः अत्र मत् अन्यः मदन्यः समासः अस्ति वा?                                                                                                               अस्ति चेत् कः समासः
मत् अन्यः मदन्यः हाँ षष्ठी तत्पुरुषः षष्ठी तत्पुरुषः वा अ, मद्गृहम् अस्मत् आं महोदय षष्ठी तत्पुरुषः खलु अस्मद् युष्मत् अत्र केवलं सन्धिः अस्ति वा समासः अपि अस्ति वा अत्र प्रायः समासः न अस्ति वा मदन्यः प्रायः केवला सन्धि अन्यविचारः अस्ति वा No, I'm not sure, Mahodaya. I mean, because I'm not kind of familiar with this stuti, so. चिन्ता नास्ति we are just doing the व्याकरणांश so he is saying who is more dayaniya than me and who is more dayalu than you, that's all the meaning is. अन्येषां समासः एव महोदय समासः अस्ति वा कथं वक्तुं शक्नुमः समासः अस्ति वा केवलं सन्धिः इति किमर्थं चेत् मत् इति पदस्य प्रातिपदिकं तत्र नास्ति किल मत् एव तिष्ठति तत्र मत् सन्धिः अनन्तरमेव अस्ति प्रथमं समासे सन्धिः अन्तर्गतम् अस्ति अस्तु अन्येषां विचारः कः does everybody agree with that? Yeah, it is sandhihi cha samasascha. So samase antargatah sandhihi. So षष्ठी तत्पुरुषः समासः जश्व सन्धि. उत्तमम्. अहं स्लैड् मध्ये श्लोकस्य सम्पूर्णं लिङ्क् प्रेषितवान् चलनचित्रमुद्रणमपि प्रेषितवान् अनन्तरं पश्यन्तु उत्तमं महोदय अस्ति प्रश्नः मत् अन्यः इत्युक्ते तत् पञ्चमी तत्पुरुषरूपेण आगच्छति वा तत् षष्ठी वा तत् अत्र मम अन्यः नास्ति किल मम अन्यः अस्ति चेदेव षष्ठी तत्पुरुषः भवेत् right it cannot be षष्ठी तत्पुरुषः because it is not मम अन्यः so प्रायः सन्धिः एव पंचमी तत्पुरुष पंचमी तत्पुरुष प्रायः द्रष्टव्यम् न सन्धिः केवलं सन्धिः अस्ति चेत् अस्मत् इति प्रातिपदिकस्य आदेशः तत्र आगच्छति किल मत् applies to any samasa for ekavachana मत् प्रायः पंचमी तत्पुरुषः द्रष्टव्यम् I don't remember all the rules for panchami अस्तु चिन्तयन्तु अहमपि चिन्तयामि अन्ये प्रश्नाः सन्देहाः सन्ति वा अत्र समापयामः वा महोदय तद्विहाय अस्तु समयः अभवत् मङ्गलश्लोकं कृत्वा समापयामः तदनन्तरं रुक्मिणी महोदय भवत्याः प्रश्नं पृच्छतु हर्ष महोदय मङ्गलश्लोकं करोतु कृपया
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरि ओम नमो गुरुभ्यो नमः धन्यवादः महोदय। धन्यवादः महोदय।